आम्। ओम शारदा शारदां भोज वदना वदनाम्भुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। श्री गुरुभ्यो नमः। नमस्सभायै। विदन्त्येवेदं विदितवेदितव्याः भवन्तः सर्वेऽपि यत् संस्कृतसप्ताहं निमित्तीकृत्य आरब्धा इयं सप्ताहमाला सप्ताहव्याख्यानमाला श्रवणसंस्कारार्थम् इयं सप्ताहात्मिका संभाषण श्रवणसंस्कारमाला व्याख्यानमाला आरब्धा वर्तते। अस्याः मालायाः प्रथमं कुसुमं ह्यः विकसितम्। अद्य तावत् द्वितीयम् अपि कुसुमं विकसितं भवति। अस्मत् महत् सौभाग्यं यत् श्रीमद् भागवत श्रवणेन अस्माकं सर्वेषामपि करणानां तृप्तिः मनसः च शान्तता भवत्येव। तत्र च अस्माकं मान्याः गण्याः विद्वद्वरेण्यः तुषारबन्धुपाध्याय महोदयाः समागताः सन्ति। तेषाम् अहं हार्दं स्वागतम् अस्मिन् कार्यक्रमे पुनरेकवारं व्याहरामि। कार्यक्रमस्य निर्विघ्नतया परिसमाप्त्यर्थम् आदौ तावत् वन्दना भगिनी अत्र अस्ति, वन्दना माताजी अस्ति। एताम् अहं सम्प्रार्थये यत् मङ्गलाचरणं कृत्वा एतस्य कार्यक्रमस्य एतस्याः सभायाः निर्विघ्नतया परिसमाप्त्यर्थं मङ्गलकामनाः करोतु इति। वन्दना माताजी। हरे कृष्ण। ईश्वरः परमा कृष्ण सच्चिदानन्द विग्रह अनादिरादिर्गोविन्द सर्वकारणकारणी चिन्तामणि प्रखर सत्त्वसुकल्पवृक्ष लक्षावृतेषु सुरभिरभिपालयन्तम् लक्ष्मी सहस्रशतसम्भ्रमसेव्यमानम् गोविन्दमादिपुरुषं तमहं भजामि। वेणुगणन्त अरविन्ददलायताक्षां वरहावतं समसिताम्बुधसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभम् गोविन्दमादिपुरुषं तमहं भजामि। अंगानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदोज्ज्वल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि। अद्वैतच्युतम् अनादि अनन्तरूपम् आद्यं पुराणपुरुषं नवयौवनं च वेदेषु दुर्लभं मधुर्लभम् आत्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि। धन्यवादः। हरे कृष्ण सर्वेभ्यो। एकनिमिष मुखः अस्ति रोहित् जी। क्षन्तव्यः। धन्यवादः वन्दनाजी।
यद्यपि परिचयात्मकं सत्रं यद्यपि ह्यः सञ्जातमेव अस्ति, पुनश्च महोदयस्य विषये यावद् वदामः तावत् न्यूनमेव अस्ति, तथापि अस्माकं इतोपि भागवत श्रवण लालसा, भागवत श्रवण लोलुप्यं अस्ति एव इति कारणेन अस्मत् तुच्छवचनानि अत्र समयेन न यापयामि। साक्षात् तुषारबन्धोपाध्याय महोदयम् एव महोदयस्य अत्र साक्षात् केसी शिक्षा पक्षतः अस्माकं सर्वेषामपि सहृदयानां पक्षतः हार्दं स्वागतम् अत्र अस्मिन् कार्यक्रमे पुनः पुनः अहं व्याहरामि। स्वागतकुसुमानि च महोदयाय समर्पयामि। महोदय भवतः अत्र स्वागतम्। अपरे अन्ये च अत्र ये श्रोतृगणः अत्र समागतः अस्ति, तस्यापि सम्पूर्णस्य श्रोतृगणस्य हार्दम् अत्र अस्मिन् कार्यक्रमे अहं स्वागतं व्याहरामि। सर्वेपि वयं बान्धवाः, वैष्णवाः, हरिभक्ताः अत्र आगत्य स्वकालं दत्त्वा भक्तिं, मोक्षं, जीवनस्य अस्य लक्ष्यं यत् अन्तिमम् अस्ति तत् ज्ञातुं प्रयतामहे इत्येव अस्माकं सर्वेषामपि अत्र आगन्तॄणाम् उद्देश्यमस्ति इति उक्त्वा मम वाक्यानि अत्रैव अहं समापयामि। तुषारबन्धोपाध्याय महोदय, भवतः कृते इदानीं पूर्णतया एषः मञ्चः अस्ति। भवतः व्याख्यानं वयं सर्वेपि शृणुमः। धन्यवादः महोदय। नमांसि भूयांसि। नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमति भक्ति वेदांत स्वामी निति नामिने। ध्वनि आयाति वा दृश्यते वा सम्यक् रूपेण? आं महोदय, सर्वं समीचीनतया चलति। निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुका। सदाम्बोधिभाषं गलत्पुष्पहासं जगत्सन्निवासं सदा दिव्यभाषं गदाचक्रशस्त्रं लसत्पीतवस्त्रं हसच्चारुवक्त्रं भजेऽहं। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। पादौ यदीयौ प्रथमो द्वितीयौ तृतीयतुर्यौ कथितौ यदूरु नाभिस्तथा पंचम एव षष्ठो भुजान्तरं दोर्युगलं तथान्यो कंठस्तु राजन्नवमो यदीयो मुखारविन्दं दशमः प्रफुल्यम् एकादशो यस्य ललाटपट्टं शिरोऽपि तु द्वादश एव भाति तमादिदेवं करुणानिधानं तमालवर्णं सुहितावतारम् अपार संसार समुद्र सेतुं भजामहे भागवतः स्वरूपम्। श्रीरामः शरणं समस्तजगतं रामं विना का गति रामेण प्रतिहन्यते कलिमलं रामाय सर्वं वशेत्। रामान्नास्ति परतरं परायणं रामस्य दासोऽस्मि अहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरः। केशी शिक्षा संस्थान द्वारा प्रणयनः सप्तदिवसात्मकं संस्कृत कथा यज्ञ इति अत्र प्रास्तूयन्ते। अस्माकमपि सौभाग्यमस्ति संस्कृतस्य व्याजेन भागवतस्य श्रवणं
भागवतस्य व्याजेन संस्कृतस्य श्रवणम्। अतः गतेस्मिन् दिवसे अस्माभिः भागवतस्य स्वरूपं किञ्चित् प्रतिपादितम्, एवं च भगवतस्य अनुयायिनां वर्णनम् अस्माभिः कृतम्। इदानीं तदेव इतोपि अग्रे बहवः विषयास्तत्र सन्ति श्रीमद्भागवते। सर्वासां पुराणानाम् अयं तु निलयः, रसस्य आलयः। अतः बहवः विषयास्तत्र सन्ति। भगवतस्य महिमा, भागवतस्य महिमा, भागीरथ्याः महिमा वर्णनं, नामस्य महिमा वर्णनं सर्वं तु तत्र अस्ति। शनैः शनैः यथाशक्ति यथामति वयं भागवतस्य चर्चां कुर्मः। स्मरन्तः स्मारयन्तश्च मिथो घौघहरो हरिं भक्त्या संजातया भक्त्या बिभ्रद् उत्पुलकां तनुम्। भगवतस्य भक्तानाम् अयमेव कार्यम्। नामस्मरणं, भागवत श्रवणं, देवार्चनम् इत्यादि तु अस्माभिः विधीयमानेषु प्रयत्नेषु मुख्यभूतः। यत्किमपि वयं वदामः शृणुमः अस्मादृशजनानां कृते तत्तु न्यायशास्त्रेण गोपुच्छस्मस्मग्रभागः इति न्यायः भवति। गोपुच्छे लोमगणाः भवन्ति। तत्र एकस्य लोमस्य अग्रभागवत् अस्माकं ज्ञानम्। तत्र भागीरथ्याः तटे सञ्चिताः सिकतागणवत् ज्ञानम् अस्ति। तत्र किञ्चिदेव वयं जानीमः। भगवद् अनुकंपया, भागवत अनुकंपया भवतु। यदा भागवत कथायाः प्रारंभं संजातं तस्मिन् समये देवाः तत्र समागताः। देवानां विषये श्रीमद्भागवतस्य टीकायां वर्णितमस्ति स्वकार्यकुशला देवाः, सुराः स्वकार्यकुशलाः। ते सर्वदैव स्वस्य लाभाय चिन्तयति। ऐहिक आमुष्मिक फललाभाय एव ते चिन्तयन्ति, न तु भगवद्धामस्य लाभाय ते प्रयतन्ते। अतः परीक्षित महाराजः तत्र समायासीत् कथाश्रवणाय। सुखदेव गोस्वामी वर्यः कथादिकं तत्र प्रास्तुयन्ति। तस्मिन् समये सुधाकुम्भं गृहीत्वैव देवास्तत्र समागमन्। देवाः तत्र आगतवन्तः। आगत्य ते ब्रुवन्ति यद् कथा सुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। परीक्षित महाराजस्तु 7 दिवसानन्तरं स तु महाप्रयाणं करिष्यति एव। अतः तेषां जिजीविषा वर्तते। अतः अस्माकं सम्मुखे, अस्माकं हस्ते अमृतभाण्डमस्ति, भवतां हस्ते कथामृतमस्ति। इदानीम् एतत् सुधां गृहीत्य कथासुधां प्रयच्छस्व इति ते ब्रुवन्ति। परीक्षितः इति शब्दस्य अर्थः यस्य परीक्षा संजातम्। अतः स तत् श्रुत्वा वदति यद् मम अमृतेन किमपि कार्यं नास्ति। मम तु कथाश्रवणस्य लालसा हृदि वर्तते। क्व काचः क्व मणिर्महान्, कथास्तु मणिसमाना।
अतएव तैः प्रतिषिध्यं यत् अहं नेच्छामि, अहं सुधां नेच्छामि, अहं कथा सुताम् एव श्रोतुम् इच्छामि। सूराणामपि विषये वर्णनं श्रीमद्भागवते कुत्रचित् वयं द्रष्टुं पारयामः। यथा लेखकरूपेण तु गणेशः इव आसीत्, तेनैव मुख्य लेखकः आसीत्। व्यासदेवेन सर्वम् उक्तम्, एवं च गणेशेन तत्सर्वं लिखितं शास्त्रादिकं। तस्मिन् समये तदर्थं रामानुजाचार्यस्य अनुयायिनः श्रीसम्प्रदायिनः गणेशस्यापि स्मरणं करोति प्राग् पूर्वम्। अतः गणेशेन उक्तम् अहं तु लिखितुं पारयामि, परन्तु निर्गलितरीत्या वक्तव्यं खलु। कथञ्चित् यदि विघ्नः जायते तर्हि अहं न लिखामि। अतः अविरतं वक्तव्यम्। तदा व्यासदेवेन चिन्तितम् अयं तु महान् क्लेशः खलु, अविरतं वक्तव्यं निर्गलितरीत्या। कथञ्चित् यदि दोषः जायते तर्हि सः न लिखिष्यति। तस्मिन् समये व्यासदेवेन चिन्तितं यत् किञ्चित् अत्र शर्तावली प्रयोज्य अस्ति। तत् किं? यत्किमपि भवान् लिखिष्यति तत्तु भावम् उपजीव्य सम्यक् रूपेण तत्सर्वम् आकलय्य लेखनीयम् भवतु। तथापि कथने तु किञ्चित् समयः आवश्यकः खलु। चिन्तितव्यं, पुनः वक्तव्यं क्रमानुसारेण। तस्मात् कारणात् कुत्रचित् व्यासदेवेन कूटम् इति दत्तं। कूटं तत्तु व्यासकूटरूपेण शास्त्रेषु उद्घोष्यते, व्यासकूटम्। तस्य अर्थः इदमस्ति यद् आङ्ग्लैः यत् रिडल्स् इति अभिधीयते, पज़ल्स् और रिडल्स्, व्यासकूटमध्ये एकः मम मनसि इदानीम् आयाति। केशवं पतितं दृष्ट्वा द्रोणः हर्षमुपादयत्। कौरवाः रुदन्ति हा केशव हा केशव। कौरवं पतितं दृष्ट्वा, इदानीं गणेशः चिन्तयति महाभारते कुत्रापि केशवं तु न पतितम्। अतः केशवं यद्यपि सः पतितं, तथापि तद्दृष्ट्वा द्रोणाचार्यः किमर्थं हर्षमुपादयत्? केशवं पतितं दृष्ट्वा द्रोणः हर्षमुपादयत्। भवतु, तदपि यदि सत्यं भवति, इदानीं कौरवाः रुदन्ति। केशवं पतितं दृष्ट्वा कौरवाः रुदन्ति। तदपि विस्मयकरं खलु, तत्तु भवितुं नार्हति। किम् उक्त्वा रुदन्ति? हा केशव हा केशव इत्येव व्यासकूटम्। एतत्तु सामान्य आक्षरिक अर्थः। एतस्य मुख्य अर्थः भवति केशव। के एतत्तु जलस्य अपरः नाम के। जले शवम्, जले शवं दृष्ट्वा। महाभारते युद्धे गंगातीरस्थ सिकतागणवत् बहवः शलभीकृतः। अतः सैनिकाः ये मृताः सर्वेषां तत्र दाह संस्कारादिकं न संभवति। अतः तेषां जले निक्षेपणं भवति। अतः जले शवं गच्छति। तद्दृष्ट्वा द्रोणहर्षम् उपादयत्। द्रोणस्य अपरः अर्थः काकः, वायसः इति भवति। अतः काकः तु
हर्षमुपादयत्। अहो, तेषाम् आनन्दं भवति। परन्तु कौरवाः रुदन्ति। कौरवस्य अर्थः शृगालः। शृगालः तीर्त्वा तत्र गन्तुं न पारयति जले, अतः ते तटे संस्थाय रुदति, हा केशव जले केशव जले केशव, जले शवम इति गच्छति, तद् दृष्ट्वा ते रुदन्ति इति व्यासकुटम्। बहुत्र एतस्य प्रयोगं विशेषरूपेण महाभारते वयं द्रष्टुं प्रभवामः। यदा व्यासकुटस्य प्रयोगं व्यासदेवः करोति, यथा अस्माकं मार्गगमनसमये स्पीड ब्रेकर इति भवति किल, तथैव तस्य चिन्तनेन किञ्चित् समयः गच्छति। तस्मिन् समये व्यासदेवेन यत्किमपि वक्तव्यं तद्विषये चिन्तनं करोति। भवतु अयं तु देवतानां सुराणां विषये मम मनसि इदमागतम्। शृण्वतां शकतां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यभद्राणि विधुनोति सुहृत्सताम्। भागवत कथा श्रवणेन किं भवति? शृण्वतां स्वकथां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो ह्यभद्राणि, हृदयन्तस्थितस्य अभद्राणि समूहानि सर्वाणि नश्यन्ति। भागवत कथा श्रवणेन इव तत् भवति। नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवतीरुत्तम श्लोके भक्तिर्भवति नैष्ठिकी। नियमित रूपेण भागवत श्रवणेन अस्माकं हृदयस्थितस्य अघराशीनाम् उन्मूलनं विनाशं तु जायते एव। अतः ये भागवताः भागवतोत्तमाः ब्रुवन्ति अभ्यर्थकालत्वम्। वैष्णवानां कृते इदं तु अत्यावश्यकम्। प्रजल्पेन समयः मागच्छेत्, अन्येषां छिद्रान्वेषणे समयं मागच्छेत्। सर्वदैव भागवत भागवतस्य कथारसे एव वयं निमज्जमानः भवामः इत्येव अत्र आशयः। भगवतस्य श्रीमद् शंकराचार्यैः उक्तं भगवतस्य निरूपण विषये समस्त दोष शोषणं समस्त लोक पोषणं। भगवतस्तु समस्त दोषाणां शोषणं कुर्वन्ति, नाशनं कुर्वन्ति। भागवतस्य अधिकारिणः विषये तदनन्तरं किञ्चित् चर्चां भवति किञ्चित्। के अधिकारिणः? श्रवणाधिकारिणः, कीर्तनाधिकारिणः के सन्ति? तत्र लिखितमस्ति परमो निर्मत्सराणां सताम्। मात्सर्यहीनाः एव भागवतस्य अधिकारिणः। मात्सर्यहीनाः, परश्रीकातरता रहिता जनाः एव भागवतस्य अधिकारिणः। ते एव वक्तुं पारयति। पुनश्च तद् किञ्चित् विपुलीकृत्य स्पष्टीकृत्य इतोपि एकं श्लोकम् आयाति। स्थाने स्थिता श्रुतिगतां तनुवाङ् मनोभिर्। स्थाने स्थिता श्रुतिगतां। स्थाने स्थित एतस्य सामान्य अर्थः भवति एकत्रैव स्थाने यः तिष्ठति, परन्तु मुख्यरूपेण तन्नास्ति। ये त्रितापक्लेशाः भवन्ति, आदिदैविक, आदि आध्यात्मिक, आदि भौतिक, इदं सर्वं
ये सम्यक् रूपेण शोढुं शक्नोति, अचल मनस्काः भवन्ति, विमल मनस्काः भवन्ति। ये जनाः सामान्य रूपेण दुःखेषु उद्विग्नमनाः, सुखेषु विगतस्पृहाः स्पृह तथा न भवन्ति, तादृशजनाः एव अधिकारिणः धीराः इति उच्यते। धीराः एतस्य अर्थः खड्गायुधेषु निष्णातः तथा नास्ति, प्रयोगे निष्णातः। धीरः एतदर्थे स्थाने स्थिता श्रुतिगताम्, यत्किमपि मम भाग्यवशाद् भवति तत्सर्वं सहनं कृत्वा तत्सर्वं मम एव प्रारब्ध कर्मम् इति मत्वा ये भगवत् पादपङ्कजयोः सेवनरताः भवन्ति, तादृशाः जनाः एव अधिकारिणः। अत्र तु भागवतमस्य प्रथमस्कन्धे इदं सर्वं प्रतिपादितम्। इदानीं सर्वेषां तु चेतदर्पणस्य स्वच्छता न भवति। इदं महद् कलिकोलाहले विगतकल्मषाः निर्धूतकल्मषाः तु अङ्गुलिमेया एव, विरलाः एव। सर्वेषां तथा भवितुं न अर्हति। यतो हि श्री चैतन्य चन्द्रोदये उक्तम् अस्मिन् विषये, यह कालकलिर्बलिनः यह इन्द्रियवैरिवर्गाः, कालकलिर्बलिनः यह इन्द्रियवैरिवर्गाः हहक्कयामि किमहं करोमि चैतन्यचन्द्र यदि नाद्य कृपां करोषि। अतः अस्माकं स्वप्रचेष्टया वयं विमलमनस्काः निर्मलमनस्काः द्वन्द्वादिरहिताः भवितुं न पारयामः। तत्र तु किंचित भागवतस्य अनुकंपा अपेक्षते एव। तद्विषयेपि श्रीमद्भागवत में तादृशजनानां कृते श्लोकरूपेण वर्णितमस्ति। जातश्रद्धमत्कथासु निर्विण्णः सर्वकर्मसु येषां मम कथायां रुचि तु जातः एव। जातश्रद्धमत्कथासु निर्विण्णः सर्वकर्मसु, कस्मिन्नपि विषये तेषाम् आसक्तिर्न भवति। वेदः दुःखात्मकान् कामान् परित्यागे अपि अनीश्वरः। सः जानाति यद् इदं कामान् तु अस्माकं बन्धनाय एव। तद् ज्ञात्वापि ते तत् त्यक्तुं न पारयति। तादृशा जनाः बहवः। वेदः यद्यपि सः जानाति यद् कामान् तु अस्मान् बध्नाति अस्मिन् प्रपञ्चे अस्मिन् संसारे अस्मान् बध्नाति, तथापि तद् ज्ञात्वापि ते बहिः आगन्तुं न पारयति। तादृशजनानां कृते वर्णितमस्ति अत्र वेदः दुःखात्मकान् कामान् परित्यागी अपि अनीश्वरः। किं करणीयं? ततो भजतो मां प्रीतः श्रद्धालु दृढनिश्चयः जुषमानश्च तान् कामान् दुःखोदर्कांश्च गर्हयन्। इदानीं यदि तथा स्थितिर्भवति, परन्तु अनन्यनिष्ठया वयं भगवतस्य सेवायां भागवतस्य सेवायां सन्निरताः भवामः, तर्हि ये विषयाः पापराशि समूहः अस्माकं हृदि निवसन्ति, पापराशि समूहानां समूल उत्पाटनं तु अवश्यमेव भवेयुरेव। अतः सततं स्मर्तव्यं विष्णुं विस्मर्तव्य न जातुचित् सर्वविधि निषेधः स्युरे तयोरिव किंकराः।
यत्किमपि करोति, यत्र कुत्रचित् भवति, सर्वेस्मिन् कार्ये भगवतस्य नाम स्मरणं तु सर्वदैव भवेत्। श्रवण कीर्तन स्मरण वंदन पाद सेवन दास्यम्। अतः श्रवणं भवति तदपि हिताय, कीर्तनं भवति तदपि हिताय, अस्माकं हिताय एव। पाद सेवनं परिक्रमा इत्यादिकं भवति तदपि हिताय। एतादृश रूपेण नवधा भक्ति अस्माकं शास्त्रेषु उपवर्णितं वर्तते। अतः यत्र कुत्रचित् अस्माकं अधिकारजनितः आसक्तिर्भवति तत्रैव सम्यक् रूपेण संलग्नमानः भूय अस्माभिः प्रचेष्टा कर्तव्यम्। किमर्थम्? यतोहि इदं शरीरं पतत्यवश्यम्, इदं शरीरं शतसन्धि जर्जरम्। किमर्थम्? किमर्थं? भागवतस्य सेवा विषये भागवत महापुराणे सर्वत्र वर्णितम् अस्ति। एतस्य कारणं किम्? तद्विषये आयाति इदं शरीरं शतसन्धि जर्जरं पतत्यवश्यं परिणामपेशलम् किमौषधं पृच्छसि मूढदुर्मते भागवत रसायनं पिब। अतः इदं शरीरं शतसन्धि जर्जरं जर्जरिता भवति, पतत्यवश्यं परिणामपेशलम्। अत्र तु सर्वे संस्कृतज्ञाः एव सन्ति। किमौषधं पृच्छसि मूढदुर्मते। आयुर्वेद शास्त्रे मुख्य रूपेण औषध चतुष्टयं भवति। तत्तु बागभट्ट महर्षिणां लिखितम् एकं ग्रंथम् आयाति। तत्र अष्टांग हृदयं तत्र वर्णितम् अस्ति। काष्ठचिकित्सा, भस्म चिकित्सा, गुग्गुल चिकित्सा, रस चिकित्सा। तन्मध्ये रस चिकित्सा सर्वश्रेष्ठा। रसायन इति आंग्लैः यद् टॉनिक इति अभिधीयते, महालक्ष्मी विलास रसायन इति आयाति। अतः रसायन भागवत रसायनं पिब। अस्मादृश जनानां भक्तानां कृते भगवत पदद्वन्द्वे रति संपन्नानां कृते भागवत रसस्य मुहुर्मुहुः पानम् अत्यावश्यकम्। इदं शरीरं पतत्यवश्यम्। इदानीं कश्चन प्रश्नः आयाति यद् भगवत् स्मरणं तु सामान्य रूपेण भविष्यति एव, किमर्थं यौवने एव तस्य प्रचेष्टा, वार्धक्ये सामान्य रूपेण ग्राम्यजनानाम् अयम् आशयः भवति यत् सामान्य रूपेण वृद्धावस्थायां तु भगवत् स्मरणं भविष्यत्येव। तदा काम क्रोधादिकं सामान्य रूपेण क्षीयमाणा भविष्यन्ति। अतः भगवच्चरणारविन्दे रति स्वाभाविक रूपेण अभिजायते तस्मिन् समये, तथा न भवति। कुत्रचित् उत्तर भारते एकः वणिजयः आसन्। सः तु बाल्यकालाद् आरभ्य, न तो बाल्यकालात्, कैशोरावस्थात् आरभ्य सः वाणिज्यकर्मे संलग्नमानः आसीत्।
तस्य गृहे अपि सर्वे वणिजः एव। स प्रत्येकस्मिन् दिवसे गच्छति आपणे, तत्र गत्वा यत्किमपि कार्यादिकं कुर्वन्ति, सायंकाले आगच्छन्ति। अनेनैव रूपेण कालः गच्छति, धनम् उपार्जयति। तस्य एकः हिसाबरक्षकः आसीत्, यद् हिंदी भाषायां मुनिम जी इति उच्यते, हिसाबरक्षकः, अकाउंटेंट। तस्य किञ्चित् भगवत् प्रीतिर् आसीत् हृदि। अतः स प्रातः काले सायंकाले आपणे आगत्य किञ्चित् धूपम् आरार्तिकं कुर्वन्ति, गणेशस्य गीतादिकं पठति प्रत्यह। परन्तु ये वणिजः मुख्य आसन्, तेषां किञ्चिदपि भगवद् रुचिर्न विद्यते। सः वदति, यदि वयं कर्ममेव न कुर्मः तर्हि कीदृशम् इदं सर्वं प्राप्नुमः, कथम् आयाति, भगवत् कृपया तो किमपि न आयाति। अतः करणीयं, प्रचेष्टा तु करणीयम्। कालः गच्छति, इदानीं स तु वार्धक्यं गतः। 80 वर्ष वयसे आगत्य पौत्रपौत्रादिकं समन्वितः सः। यत्किमपि धनम् उपार्जनं कृतं तत्सर्वं तस्य पुत्राः सम्यक् रूपेण विभज्य गृहं त्यक्त्वा गतवन्तः सर्वे स्वकार्ये। इदानीं केवलं पत्नी अस्ति गृहे, गृहिणी, सापि लोकवार्तारता, कटुभाषिणी। गृहे अपि क्लेशः, व्यवसायोपि सम्यक् रूपेण न चलति, शरीरं जर्जरितं, रुग्णः भवति सर्वदैव। तथापि स प्रत्येकस्मिन् दिने आपणे गच्छति, सर्वं पश्यति, रात्रौ आगच्छति, भोजनं करोति, शय्यां गृह्णाति। अनेनैव रीत्या समयः कालस्तु गच्छति। एकस्मिन् दिवसे सः वदति, मया बहु प्रचेष्टितं, परन्तु पश्यतु, इदानीं किमपि लाभः न भवति, हानिरेव जायते सर्वत्र। धिक् मम जीवनं, यत्किमपि मया कृतं तत्तु सार्थकं न स्यात्, दुःखमेव उपजायते। मम पुत्रपौत्रा अपि मां न पश्यति, गृहिणी अपि सुखी नास्ति, सा अपि सर्वदैव उद्विग्न मनसाः भवति। यथा शंकराचार्येण उक्तं, यावत् वित्तोपार्जनसक्तः तावत् निजपरिवारोऽनुरक्तः, पश्चाज्जीवति जर्जर देहे, वार्तां कोऽपि न पृच्छति गेहे। इदानीं मद्विषये कोऽपि न पृच्छति, सर्वे मां तिरस्कुर्वन्ति। अतः इतः कुत्रचित् गच्छामः। तत् श्रवणमात्रेण तस्य हिसाबरक्षकः वदति, सः वदति यद् भो चलतु तीर्थाटनाय गच्छामः। तीर्थाटनं तत्श्रवणानुपदं वणिजः वदति, तीर्थाटने किं भविष्यति, किमपि प्राप्नोमि वा? सः वदति, एकवारम् आयान्तु, तेनैव भवतः ज्ञानं भविष्यति, यत्किमपि संसारे असारं खलु संसारम् इति ज्ञानं तु भविष्यत्येव। चलतु तर्हि। इदानीं ते गतः जगन्नाथपुर्यां, वाराणस्यां ते गतः।
भागीरथ्याः तटे समातिष्ठन् द्वयोरेव सायंकाले तत्र गंगायाः तटे उपविष्टासन् चिन्तयति यद् आजीवनं मया बहु प्रचेष्टितं, बहु कार्यादिकं कृतं, परन्तु अधुना कोऽपि न पृच्छन्ति, वार्तामपि न करोति, वृथैव जीवनं तु गतं। तत्र बहवः तस्मिन् तटे, तस्मिन् गंगायाः तस्मिन् तटे शवदेहः आसीत्। शवदेहस्य दाहनं, तत्र अन्त्येष्टिक्रिया अहोरात्रं तत्र भवति। तद् दृष्ट्वा स किञ्चित् कालानन्तरं वणिजः रोदिति। तद् दृष्ट्वा किमर्थं रोदिति? यदा सहकारिणः अपृच्छत् किमर्थं भवान् रोदिति खलु एतद् दृष्ट्वा, इदानीम् अवगच्छति वा जीवनस्य किमपि मूल्यं नास्ति। तत्र काष्ठादिकं स्तूपीकृतः सन्ति इतस्ततः, तस्मिन् काष्ठेनैव दाहसंस्कारं भवति। अहर्निशं बहवः शवदेहाः तत्र भवन्ति। अतः सहकारिणः चिन्तितं यद् एतस्य किञ्चित् मनसि भगवतस्य चिन्तनम् आगतं। बाल्यकालात् आरभ्य केवलं धनोपार्जनेनैव जीवनं तु गतम्, इदानीं वार्धक्ये आगत्य सः चिन्तयन्ति यद् वृथैव गतं जीवनं। तस्मात् कारणात् सः रोदिति। यदा सहकारिणः अपृच्छत् तर्हि इदानीं ज्ञातम् असारं संसारं खलु असारम् अस्ति, अत्र किमपि सारं नास्ति, दुःखालयम् अशाश्वतम्। तत् श्रुत्वा सः वदति, अस्मिन् वयसि किमर्थं माम् अत्र आनीतं? यदा अहं 40 आसं, 50 वर्षीयः आसं, तस्मिन् समये आनेतव्यम् आसीत् खलु। इदानीम् आगत्य एतद् दृष्ट्वा मम मनसि केवल क्लेशः संजायते, किमपि कर्तुं न पारयामि अस्मिन् वयसि। किमर्थं? सहकारिणः पुनः अपृच्छत्। इतोपि यदि प्रचेष्टते तर्हि अवश्यमेव भगवत् स्मरणं तु भविष्यति एव। तत् श्रवणानन्तरं सः वदति, भगवत् स्मरणस्य विषये एव भवान् सर्वदा चिन्तयति, अहं तद्विषये न चिन्तयामि। तर्हि कस्मिन् विषये भवान् चिन्तयति? अहं चिन्तयामि यत् एतावत् कालपर्यन्तं मया यत् किमपि व्यवसायादिकं कृतं, तत्र एकस्मिन् वर्षे यावत् अर्थस्य उपार्जनं मया कृतं, तत्तु अत्रत्याः वणिजाः एकस्मिन् दिवसेनैव शवदाहनार्थं काष्ठस्य विक्रयेण प्राप्नोति। अतः मया वृथैव वस्त्रस्य विक्रयणे रताः आसम्। यदि मयापि काष्ठस्य विक्रयणं कृतवान् आसम् तर्हि अस्मिन् वयसि का चिन्ता? तत् कथनस्य अर्थः अस्ति यद् अकस्मात् भगवत् स्मरणं, भागवत स्मरणं, भगवत् सेवायाः प्रेक्षा हृदि न आयाति। तत्तु सेवन मुखो हि जिह्वादौ। ये जनाः भगवत भागवत श्री चरण कमलयोः सेवनरताः भवन्ति, तेषां हृदि तत् स्वयमेव स्फुरति, तद्भावम्। तस्मात् कारणात् एव प्रह्लाद महर्षिणा उक्तवन्तः, कौमारम् आचरेत् प्राज्ञः।
धर्मानन्यान् भागवतान् इह। बाल्यकालात् आरभ्य यदस्माकं संस्कारः भवति तत्तु बाल्यकाले कैशोर अवस्थायामेव आयाति, वार्धक्येन न आयाति। तर्हि येषां तथा सुकृतिर्नासीत्, यथा वणिजः सुकृतिर्नासीत्, तस्य हृदि पूर्वजन्मस्य किमपि सुकृतिर्नासीत्, भगवद्भक्तिस्तु भगवद्भक्तसंगेन परिजायते, सत्संग प्राप्यते पुंभिः सुकृतैः पूर्वसञ्चितैः। इदानीं कस्यापि यदि पूर्वसञ्चित सुकृतिः नासीत् तस्य तु दोषः नास्ति। तत्र अजामिलोपाख्याने श्रीमद्भागवते तत्र किं वर्णितं? सांकेत्यं परिहास्यं वा स्तोभम अवहेलनमेव वा वैकुंठ नाम ग्रहणम अशेष अघहरम विदुः। यदि कोऽपि सांकेतिक रूपेणापि भगवत् स्मरणं करोति, परिहास रूपेण पश्यन्तु वैष्णवाः गच्छन्ति इति कृत्वा यदि कोऽपि हसति अस्मादुपरि, सांकेत्यं परिहास्यं स्तोभम हा कृष्ण अवहेलनमेव वा अवहेलनया हरे कृष्ण इति कुर्वन्ति, किमपि कार्यं नास्ति सर्वदैव हरे कृष्ण इति करोति। अनेनैव प्रकारेण अपि यदि कोऽपि हरे कृष्ण श्रीरामः इत्यादिकं ब्रवीति तस्यापि उद्धारो जायते इति तु भागवतस्य 11 स्कन्धे वर्णितमस्ति अजामिलोपाख्याने। सांकेत्यं परिहास्यं वा तदेव श्रील जीवगोस्वामी वर्येण तेषां पुस्तके श्री हरिनामामृत व्याकरणस्य मंगलाचरणे उल्लिखितम्। हरिनामावली वलितं व्याकरणं वैष्णवार्थ आचिन्नः। किं भविष्यति? वैष्णवानां कृते डुङ्क्रिङ्करणे एतस्य किमपि प्रयोजनं नास्ति। नहि रक्षति डुङ्क्रिङ्करणे इति शङ्कराचार्यैः उक्तम्। इदानीं केवलं सूत्रस्य स्मरणम् आकलनेन अस्माभिर्किमपि लाभः, पारमार्थिक लाभः, लौकिक लाभस्तु अस्ति एव, किन्तु पारमार्थिक लाभः तत्र नास्ति। अतः वैष्णवा नेच्छन्ति तत्। तदर्थं हरिनामावली वलितं ह्रस्व इति न ब्रवीति जीवगोस्वामी वर्यः। वामनः दीर्घ इति न ब्रवीति, त्रिविक्रमः। इतोपि एकः सूत्र आयाति तत्र, दशावतार एकात्मके मिलित्वा त्रिविक्रमः। इदानीं यः कोऽपि हरिनामामृत व्याकरणस्य अध्ययनम् अध्यापनं करोति तस्यापि परोक्षरूपेण नाम स्मरणमेव भवति। तस्य पोषणाय, तद्भावस्य पोषणाय इदं श्लोकं, भागवतस्य इदं श्लोकं श्री हरिनामामृत व्याकरणस्य मंगलाचरणे भगवत्पादैः उद्धृतं। सांकेत्यं परिहास्यं वा स्तोभम अवहेलनमेव वा वैकुंठ नाम ग्रहणम अशेष अघहरम विदुः। अशेष अघहरम जन्मार्जित पापराशिन् व्रजे प्रसिद्धं नवनीत चौरम गोपांगनानां च दुकूल चौरम अनेक जन्मार्जित पाप चौरम चौराग्रगण्यं पुरुषं नमामि। अनेक जन्मार्जित पाप चौरम। पश्यन्तु अत्र रसिकानां भावम्। धनं च मानं च तथेन्द्रियाणि प्राणांश्च हृत्वा मम सर्वमेव पलायसे कुत्र धृतोद्य चौरः त्वं भक्ति दाम्नासि मया निरुद्ध। भवान् तु मम सर्वं चोरितं, परन्तु अहं किं करिष्यामि? स्वचौर्य दोषचितमेव दण्डं दास्यामि इति वदति। पश्यन्तु कियन्तो प्रेम्णः तत्र भगवतेन साकम्।
वशो मम हृदये सदीये मदभक्ति पाश दृढ़ निश्चल सन। हे कृष्ण प्रलय कोटि शतांतरेपि सर्वस्व चौर हृदयान नहीं मोचयाम। मदभक्ति पाशस्तु अतीव दृढ़ अस्ति। एक वारं बध्नामि चेत कल्प कोटि शतांतरेपि बहिर्गन्तुं न शक्नुवन्ति। तथा मम भक्ति पाश दृढ़ अस्ति इति के वक्तुं शक्नोति? अस्मादृश जना वक्तुं शक्नोति वा? पश्यन्तु कियन्तो प्रेम्णः तत्र भगवत पादस्य पादपङ्कजे तेषाम् अस्ति। यदीय नामापि हरत्यशेषं गिरि प्रसारान् अपि पापरासिन्। त्वदीय नाम भवतः नामस्मरणं ये जनाः कुर्वन्ति, भक्ताः कुर्वन्ति, तेषां गिरि प्रसारान् अपि पापराशिन् दग्धीभूताः भवन्ति। नामस्मरणं कीदृशं कर्तव्यं तद्विषये शास्त्रेषु उपवर्णितमस्ति। आल्वार संप्रदायिनः कुलशेखर महाराज कुलशेखर उद्धृतं तदश्मसारं हृदयं वतेदं यद्गृह्यमान हरिनामधेय न विक्रियताथ यदा विकारो नेत्र जलम गात्र रुहेषु हर्षः। नाम श्रवण मात्रेण यदि गात्रे रोमहर्षणं न जायते, वदनं गदगद न भवति, नेत्रे जलं न आयाति, तर्हि तत् कीदृशं नामस्मरणं? नामस्मरण मात्रेण अष्टसात्विक विकारादिकं भवेत् इत्येव अयम् अर्थः। कंठः अवरुद्धः भवेत्। नामस्मरणस्य अयमेव प्रथा। पवनपुत्रः वानरः हनुमतः किं ब्रुवन्ति? यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पबारी परिपूर्ण लोचनं नमामि राक्षसान्तकम्। यत्र यत्र रघुनाथ कीर्तनं भवति तत्र अहं तु अवश्यमेव आगमिष्यामि, तत्र अवश्यमेव भवामि। अहं तत्र अहं कीदृशं भवामि? बाष्पबारी परिपूर्ण लोचनं। तत् श्रवणमात्रेण मम चक्षुषा अश्रुधारा प्रवहति, भावावेगेन अहं परिप्लुतः भवामि इत्येव अयम् एव अर्थः। साक्षात् भगवतेन नारदस्य प्रति किम् उक्तं? भगवतः कुत्र निवसन्ति? गोलोके वा वैकुंठे वा? नाहं वसामि वैकुंठे योगिनां हृदयेन च यत्र यत्र मद्भक्ताः गायन्ति तत्र तिष्ठामि नारदः। हे नारद, अहं वैकुंठे न वसामि, योगिनां हृदये अपि न वसामि, यत्र यत्र मद्भक्ताः गायन्ति तत्र तिष्ठामि नारदः। अयमेव कथायाः महात्म्यम्। अतः स्मरन्तः स्मारयन्तश्च मिथो घोघो हरो हरिं। यः कोऽपि शृणोति, स्मरति स्मारयति, शृणोति श्रावयति, तौ द्वौ एव लाभौ प्राप्नुतः। अतः भगवन्नाम श्रवणं तु सर्वदैव भवेत्। वैष्णवजनानां संगस्तु सततं कामये। पुराणेषु कुत्रचित् एक उपाख्यान रूपेण एक कथाम् आयाति, तदुक्त्वा अहं समापयिष्यामि। वने कुत्रचित् वने एकः जम्बुकः जम्बुकिश्च जाम्बुकी ते द्वयो गच्छन्तः स्तः। उदरे बुभुक्षा वर्तते,
क्षुधार्तः ते तौ गच्छन्तौ इतस्ततः भोजनम् अन्वेषणाय। तत्र भूमौ श्मशानस्थले भूमौ नद्याः तटे एकः मनुष्यस्य मस्तकं मौ पतितमस्ति। तद् भोजनाय जाम्बुकी गच्छति। गत्वा प्रथमं तु ते जिघ्रन्ति सम्यक् रूपेण, अयं भोज्य अस्ति न वा, सम्यक् अस्ति न वा तद् दृष्ट्वा जाम्बुकी आयाति। पुनः जम्बूकः गच्छति तद् भोजनाय। जाम्बुकी वदति, रे जम्बूक मुञ्च मुञ्च, न भोक्तव्यं न भोक्तव्यं। किमर्थं? न जातु यस्य न यस्य कर्णपथोपेतो जातु नाम गदाग्रज। गदाग्रजस्य नाम यस्य कर्णयोः न संजातं तादृशं मृतशरीरस्य भक्षणं न करणीयम् इति जम्बूकस्य पति वदति। अतः नाम स्मरणं तु अवश्यमेव करणीयं। भगवत भागवत सेवनं तु एकमेव ध्येयमस्ति। विशिष्टया रीत्या अस्माकं संप्रदाये भागवत श्रवणं, भगवत अर्चनं, नाम श्रवणं एतेषां विशेष महात्म्यम् अत्र वर्तते। अतः भवन्तः ये प्रयत्नं कुर्वन्तः सन्ति संस्कृतस्य संवर्धनाय, तत्र तद्वारा गीर्वाण्यैव शास्त्राणाम् अध्ययनम् अध्यापनम् अस्मिन् विषये भगवन्तं प्रार्थये यद् भवताम् इमं प्रचेष्टा फले ग्रहीर्भूयात्। एवं च इतोपि प्रत्येकस्मिन् वत्सरे वयं संस्कृत सप्ताह रूपेण यापयामः। अतः अस्माकं सर्वेषाम् एकैकं कर्तव्यं भवति। सर्वे मिलित्वा एकं कर्तव्यं वर्तते, तत्तु सुरसरस्वत्याः संप्रसारणं प्रचारणम्। अत्र भवादृशजनाः ये ये कुर्वन्ति तद्दृष्ट्वा नितरां मोदामहे, अयमेव अभीप्सितम्, अयमेव अस्माभिरावश्यकं। विशेषतया अस्माकं संप्रदाये तथा पारंपरिकरीत्या पठनस्य केन्द्राणि न विद्यन्ते। यतो इतस्ततः गत्वा किञ्चित् यत्किमपि वयं ज्ञातुं पारयामः, सम्यक् पृष्ठपोषकता अत्र न विद्यते। अत्र उपस्थिताः जनानां मध्ये कोऽपि राजस्थानदेशतः आयाति, कोऽपि मध्यप्रदेशतः आयाति, कोऽपि कन्नडदेशीयाः, परन्तु सर्वेषाम् आत्मा तु एकमेव। अयं यद् अंतरात्मा, भारतवर्षस्य अंतरात्मा तत्तु एकमेव। किमर्थं? यतो हि ये कन्नड़ भाषायां साहित्यादिकं साहित्यादिकं लिखति उत वा काव्यादिकं लिखति, तत्सर्वं तत्र वयं तु सामान्य रूपेण तद् भाषायां ज्ञातुं न पारयामः, परन्तु तद्यदि संस्कृतेनैव लिखितं वर्तते तत् पठित्वा वयमपि ज्ञातुं पारयामः। तद्दृष्ट्वा तस्मिन्नेव प्रकारेण वयं ज्ञातुं पारयामः। यथा बलदेव भूषणः तु ओडिशावासिनः आसीत्, ओडिशादेशे उत्पन्नः आसीत्,
ते संस्कृतेनैव लिखितवन्तः। जयदेव गोस्वामिनः वङ्गवासिनः आसीत्, माध्वाचार्यः कन्नडदेशीयः आसीत्। ते यत्किमपि लिखितवन्तः, कुलशेखर मलयाळी आसीत्, केरलदेशीयः, परन्तु तेषां हृदयस्थितं भावं वयं मुकुन्दमालस्तोत्रेण ज्ञातुं पारयामः। अतः भारतवर्षस्य अंतरात्मा संस्कृतमेव। संस्कृतस्य विनाशं, संस्कृतस्य ह्रासम् एतदर्थे सनातनधर्मस्य ह्रासमेव। अतः अस्माभिर्विधीयमानेषु प्रयत्नेषु मुख्यभूतः गो गीता गीर्वाण्याः संरक्षणम्। केरलदेशीयाः, केरलप्रान्तस्थाः एकः लेखकः, कवयः आसन्। ते वृन्दावनस्य विषये तथा उपवर्णितं यद् पठन संस्कृतेनैव लिखितं, तत् पठनमात्रेणैव संस्कृत वृन्दावनस्य स्मरणमायाति। परन्तु अतीव विस्मयस्य विषयमिदं, ते कदापि वृन्दावनं न दृष्टवन्तः साक्षात् रूपेण, परन्तु वृन्दावनस्य महिमा वर्णनं, यमुना कीदृशमस्ति, गिरिराज कीदृशमस्ति, तत्सर्वं लिखितवन्तः। तत् पठनेन वयं ज्ञातुं पारयामः यत् संस्कृतमेव अंतरात्मा। अस्माकं भावस्य आदानप्रदान, ये वंगदेशीयाः, उत्तरभारतीयाः, दक्षिणभारतीयाः, तेषां तु भिन्न भिन्न आचार विचारादिकं, व्यवहारादिकं, भाषादिकं भवन्ति, परन्तु अंतरात्मा कीदृशम् अस्ति तत्तु संस्कृतेनैव ज्ञायते। अतः संस्कृतस्य अतीव आवश्यकता विद्यते। इदं यद् भवद्भिः परिकल्पितं संस्कृतसप्ताहम् इति तु अयं तु अतीव श्लाघनीयम्। भवतु नामः। तर्हि पुनः मिलामः। श्वःपि अनेनैव रीत्या कार्यक्रमाः भविष्यन्ति। भवतां सर्वेषाम् आशीर्वादः मम उपरि भवेत्, ममापि संस्कृतस्य अभिवृद्धिर्भवेत्। स्मरन्तः स्मारयन्तश्च संस्कृतेनैव भगवद्भागवतस्य स्मरणं भवेत् इति उक्त्वा अहम् अत्रैव उपसंहरामि। नमो नमः। धन्यवादाः महोदय। भवतां व्याख्यानेन यद्यपि इतोपि होराद्वयं यदि भवति तर्हि आनन्देन अत्र श्रोतुं वयं शक्नुमः इति तादृशम् अस्माकं नाम भवतः तादृशं शैली अत्र अस्ति। न एषः मम अनुभवः, परन्तु सर्वेषामपि मुखस्य उपरि एकं स्मितं यत् दृश्यते, नाम किञ्चित् स्मैल् इति यद् वयं वदामः, यद् दृश्यते तत् एव सर्वं लक्षयति। इतोपि यदि वयं एकहोरात्मकं होराद्वयमपि यदि महोदयः उपविश्य अत्र अस्मान् उपदिशति, भागवत रसामृतं यदि अस्मान् ददाति, तर्हि वयं निश्चयेन आनन्देन च अत्र उपविश्य स्वीकर्तुं शक्नुमः इति सर्वेषामपि अस्माकम् एषः आशयः अस्ति। यद्यपि तथापि कालेन बद्धाः सर्वेपि वयं, कालस्य मर्यादा रक्षणीया इति भवत्येव सर्वदा। तस्मात् कालस्य पुरतः सर्वेपि वयं मूकाः इति कारणेन अत्र अस्माभिः कथञ्चित् मनसि शिलाखण्डं संस्थाप्य अस्तु अधुना अत्रैव वयम् उपसंहरामहे इत्यादि वक्तव्यं भवति। यद्यपि एषः च कार्यक्रमः सप्ताहात्मकः इदानीं केसी शिक्षा द्वारा आरब्धः अस्ति, चिन्तितः च आसीत्। एतस्य लक्ष्यम् एतदेव आसीत्
संस्कृत संस्कृत द्वारा भागवत श्रवणं, भागवत द्वारा च संस्कृत श्रवणं यद् महोदयेन बहुधा उक्तमेव अस्ति। एतादृशाः बहवः विषयाः नाम संस्कृतं विषये, संस्कृतस्य विषये, भागवतस्य च विषये महोदयेन बहुविधाः विषयाः उक्ताः। व्यासकूटादिकं महोदयेन यद् उक्तं, केशवं पतितं दृष्ट्वा द्रोणो हर्षमुपागतः इत्यादि, एतादृशाः तु बहवः अन्यत् सदृशाः अपि एतादृशाः कूटाः किमर्थं तैः आश्रिताः इत्युक्ते भगवान् श्रीगणेशः तु अत्यन्त बुद्धिमान् आसीत्। सः तु यदि एकवारं यदि भवान् तिष्ठति, भवान् सम्भाषणं यदि त्यक्ष्यति, तर्हि तु अहं ततः परं न लेखिष्यामि इति तेषां तत्र एकं कान्ट्राक्ट् सैन् जातम् आसीत् पूर्वमेव। अतः तस्मात् एतादृशम् उपायैः एतेन अस्माभिः ज्ञातुं शक्यते महर्षिणा महर्षेः वेदव्यासस्य बुद्धिः कथं तीक्ष्णा स्यात्, कथं नाम तत्क्षणे निर्णयानां शक्तिः। नाम अस्माकं जीवने यदि वयम् एवं पश्यामः, अस्माकं जीवने कदाचित् तादृशाः समस्याः भवन्ति यस्मिन् समये अस्माभिः तत्क्षणं निर्णयः कर्तव्यः भवति, एतद्वा तद्वा इति। तदा किमपि न ज्ञायते। एतत् करोमि चेत् अत्र हानिः भवति, तद् न करोमि चेत् एत् हानि इति सर्वदा बहुविधानि चिन्तनानि मनसि आयान्ति। तादृशानि एव चिन्तनानि सर्वेषां मनसि भवन्ति, परन्तु वेदव्यासमहर्षिणा तु तत्क्षणं निर्णयं कृत्वा एतादृशैः मार्गैः श्रीगणेशस्य बन्धनमपि कृतं, स्वकार्यमपि साधितम्। एवमेव भक्तिविषये, नामस्मरणविषयेपि महोदयेन अत्यन्तं रमणीयरीत्या उपस्थापिताः बहवः विषयाः। तत्र तावत् एकः विषयः अत्यन्तरमणीयः आसीत्। स च कः इत्युक्ते, नामस्मरणं भवेत् कथमपि वा भवतु, अस्तु नाम दुष्टरीत्या अपि यदि कोऽपि विष्णुनामस्मरणम्, ईश्वरस्मरणं यदि करोति, तदपि तद् मोक्षाय एव कल्पते इति तु नितान्तम् अस्ति एव। काचित् कथा अपि एतद्विषये भागवतस्था वा इति अहं भागवतस्य तावत् अध्ययनं न कृतवान् अस्मि इति कारणेन कथां जानामि, परन्तु कुत्रत्या एषा कथा इति तु महोदयः एव सूचयतु। नारदस्य विषये काचित् कथा अस्ति। एकदा कश्चन कृषिकः स्वक्षेत्रे, तत्तु बहुधा कृषिकाणां तु स्थितिः कृषिकार्यं क्षेत्रेषु कुर्वन्ति, स प्रातः उत्तिष्ठति स्म, ओम हरि ओम नमः शिवाय इति सर्वम् उक्त्वा स्वकार्ये गच्छति स्म। मध्याह्ने यदा कार्यं समापयति स्म, भोजनकालः भवति, भोजनकाले भोजनं करोति स्म, तस्मिन् समये ईश्वरध्यानं करोति स्म। अनन्तरं सायङ्काले पुनः शयनसमये, सन्ध्याकाले ईश्वरनाम स्वीकृत्य एवं सर्वं तस्य आजीवनम् आसीत्। आहत्य सम्पूर्णे दिने त्रिवारं सः ईश्वरस्य नाम, विष्णुनाम संकीर्तनं करोति स्म। एकदा भगवान् श्रीकृष्णः, विष्णुः तस्मै दर्शनं दत्तवान्। वत्स, अहं भवतः उपरि बहु प्रसन्नः अस्मि, भवान् यदिच्छति तदहं भवते दास्यामि इति सर्वं तत्र अभवत्। ईश्वरभक्तिं सः पृष्टवान् इति सर्वं तत्र कथा। एतत् सर्वं दृष्ट्वा नारदस्य अत्यन्त देवर्षिः यः नारदः अस्ति, तेषाम् अत्यन्तं खेदः जातः। किमर्थं खेदः अभवत् इत्युक्ते, तेषां खेदस्य विषयः आसीत्। सः तु नाम अत्यन्त खिन्नः जातः, पुनः दुःखमनस्काः ते पुनः साक्षात् श्रीहरिनारायणस्य सकाशं गतवन्तः। तत्र गत्वा किम्, अहं तु भवतः आदिनम् अहर्निशं भवतां नाम संकीर्तनं करोमि, नारायण नारायण वदन् भवामि। प्रातः आरभ्य रात्रिपर्यन्तं, रात्रौ आरभ्य पुनः प्रातः पर्यन्तं मम एतदेव कार्यं। यत्र कुत्रापि अटामि सर्वत्र नाम संकीर्तनं कुर्वन् भवामि। मम कृते भवता कदापि दर्शनं न दत्तम्, आशीर्वादः न दत्तः। एषः कृषिकः केवलं दिने त्रिवारं चतुर्वारं वा नाम संकीर्तनं करोति, तथापि कथम् एतस्मै भवद्भिः दर्शनं दत्तम्
इति तेषाम् अत्यन्तं जिज्ञासा अभवत् नारदमुनिः। भगवान् श्रीकृष्ण नारायणः ज्ञातवान् अस्तु एषः विषयः अस्ति। तदा एकं तैलस्य पूर्णं बिल्कुल लेवल आसीत्, तादृशमेकं कंसं नारदाय दत्तम्। सम्पूर्णस्य संसारस्य परिक्रमां कृत्वा आगच्छन्तु, अस्मात् पात्रात् परन्तु एकमपि तैलबिन्दु न पतेत्। यदि तैलबिन्दुः पतति तर्हि अस्तु अहं रुष्टः भवामि इति भगवान् श्री नारायणः उक्त्वा तत् पात्रं दत्तवान्। नारदः अपि अत्यन्तं सुरक्षितरीत्या तद् हस्ते गृहीत्वा सम्पूर्णस्यापि संसारस्य एकं परिक्रमं कृत्वा आगतवान्। पश्यतु भगवन्, एकमपि बिन्दु अपि इतः न पतितमस्ति, स्वीकरोतु इति नारदः उक्तवान्। तदा इदानीं मम कृते भवान् आशीर्वादं करोति वा इति। तदा भगवान् श्रीमन्नारायणः वदति, अस्तु इदानीम् अस्मिन् चक्रे यदा भवान् सम्पूर्ण संसारस्य चक्रं कुर्वन् आसीत् तस्मिन् समये कतिवारं मम नाम संकीर्तनं भवता कृतम् इति नारायणः पृष्टवान् नारदं। नारदः, मम तु सम्पूर्णतया ध्यानम् इतः तैलं न पतेत् इत्यत्र आसीत्, एकवारमपि कर्तुं न शक्तवान् इति तेषाम् उत्तरम् आसीत्। तदा ते भगवान् श्रीमन्नारायणः वदति, पश्यतु एषः आजीवनम् एतस्य अभवत्, प्रतिदिनं कृषिकार्यं करोति, एतेन एव आजीविकां पुत्रपौत्रादिकं सर्वं पालयति, सर्वेषामपि उदरपोषणम् एतेन एव भवति, तथापि एतेन कार्येण सह एषः मम नाम संकीर्तनं करोति, न्यूनातिन्यूनं 3 वारं करोति चेदपि पर्याप्तं, परन्तु करोति किल। तस्मात् अस्माकं पार्श्वे समयः अस्ति अतः नाम संकीर्तनं कुर्मः इति भिन्नं, समयः नास्ति इति नाम संकीर्तनं कुर्मः तद्भिन्नम्। आशयः कः एतस्याः कथायाः इत्युक्ते, समयः नास्ति चेदपि न्यूनातिन्यूनम् एकवारमपि यदि वयं नाम संकीर्तनं कुर्मः तत् 1 कोटि गुणितं फलं ददाति। अस्तु अहं तु वेकेशन् स्वीकरोमि, सम्यक् वेकेशन् स्वीकृत्य वृन्दावनं सर्वत्र गत्वा आगच्छामि, तावत्पर्यन्तं तु किमपि नास्ति कार्यमस्ति, मम तु कक्ष्याः सन्ति, मम एतदस्ति तदस्ति इत्युक्त्वा एकवारमपि नाम संकीर्तनं न कृतं चेत् तत्तु न योग्यम्। उक्तमपि महोदयेन किंचिद्वा नामस्मरणं कथंचिद्वा भवेत्, परन्तु नामसंकीर्तनम् आवश्यकम् एव। अत एव प्रतिदिनं नामसंकीर्तनं कुर्मः, न्यूनं कुर्मः चिन्ता नास्ति, परन्तु अवश्यं कुर्मः, तेन अधिकः लाभः। तत्रापि नाम उपविश्य एव करोमि नास्ति, अहं तु केवलम् 1 होरा होराद्वयं सम्यक् पूजां करोमि इति अपि कदाचित् आशयः न भवेत्। बहुविधानि कष्टानि भवन्ति, बहुविधं सर्वं भवति, नाम संकीर्तनं तु न त्यक्तव्यं कदापि इत्येव आशयः। एवमेव भगवतः स्वरूपम् एकस्मिन् भगवद्गीतायाः मङ्गलश्लोके सम्यक्तया निरूपितः अस्ति। तच्च श्लोकम् उक्त्वा अहं समापयामि। भगवतः श्रीकृष्णस्य विषये एकः श्लोकः अस्ति, यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। अस्मिन् श्लोके सम्पूर्णस्यापि वेदान्तस्य सर्वेषामपि वेदानां सर्वस्यापि शास्त्रस्य सारः अस्ति। एतस्य श्लोकस्य अर्थं यदि वयं सर्वेपि अवगच्छामः, न जानीमः, ज्ञाने अवगमने च भेदः। ज्ञानं बुद्धिगतम्, अवगमनं चित्तगतम्, आत्मगतम्। अतः आत्मसात् कर्तव्यः एतस्य श्लोकस्य अर्थः। कः अर्थः एतस्य श्लोकस्य इत्युक्ते,
यं ब्रह्मा वरुणेन्द्र रुद्र मरुतः, ब्रह्मा इंद्र वरुण रुद्रादयः देवताः अपि, यं ब्रह्मा वरुणेन्द्र रुद्र मरुतः स्तुन्वन्ति दिव्यैः स्तवैः, दिव्यैः स्तवैः, दिव्यैः मन्त्रैः यत् स्तुन्वन्ति, स्तुतिं कुर्वन्ति, वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः, सामगाः इत्युक्ते वेदं ये अधीयन्ते ते महर्षयः ऋषयः, ते अपि वेद नाम गानरूपेण यस्य गानं कुर्वन्ति, ते गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा, ध्यानावस्थितः ये ऋषयः सन्ति तद्गतेन मनसा पश्यन्ति यं योगिनः, योगिनः ये सन्ति, ये स्वकीयम् एकं जीवनं न अपितु सहस्राधिकानि जीवनानि केवलम् ईश्वर भक्तावेव समर्पितवन्तः, तत्तादृशाः यं ये योगिनः सन्ति ते यं स्मरन्ति ध्यानावस्थित तद्गतेन मनसा, सो मनसि यं चिन्तयन्ति, यस्य ध्यानं कुर्वन्ति, ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुः सुरासुरगणा, अंतिम पंक्तिः इत्युक्ते सर्वस्यापि सारः, यस्य अन्तं न विदुः, विदुः अर्थात् जानन्ति, यस्य अन्तं न जानन्ति के अस्मादृशाः मनुष्याः न, सुरासुरगणाः, सुराः देवाः असुराः दैत्याः, सुराः असुराः च वा यस्य अन्तं आदिं च न जानन्ति तत्तादृशाय देवाय वयं नुमः, अस्माकं नमस्कारः। तत्तादृशः अस्माकं नारायणस्य भगवतः भक्तिः अस्माभिः प्राप्ता अस्ति, एतादृशस्य भगवतः नाम संकीर्तनार्थं भगवत कथाश्रवणस्य पुण्यम् अस्माकं कृते लब्धमस्ति इत्युक्ते एतत्तु अदृष्टमेव, पूर्वजन्म कृत कर्म एव एतादृशं भवति, येन एतादृशस्य सुंदर व्याख्याता कश्चन अस्माकं कृते लब्धः, यः सुंदरैः व्याख्यानैः सुंदराभिः कथाभिः अस्माकं ज्ञानवर्धनम् अस्माकं पुण्यवर्धनं च कृतवान्। एका काचित् उक्तिः किरातार्जुनीय भवति, अनिष्टस्य च अपथ्यस्य वक्ता श्रोता च दुर्लभः इति एव किल तुषार महोदय? इति इत्युक्ते श्रोतुं योग्यं यद् भवति तादृशस्य वक्ता श्रोता च दुर्लभः भवति, नाम योग्यं कोऽपि श्रोतुं न इच्छति, कोऽपि वक्तुमपि न इच्छति, अत्र द्वयमपि अस्ति, श्रोतारः अपि सन्ति वक्ता अपि अस्ति अस्माकं महोदय। अस्मात् महोदय भवतः तु अत्यन्तम् अहं तु नाम मत्सकाशे भवतः कृते शब्दाः न सन्ति, निश्चयेन सर्वेषाम् अस्माकं पुण्यमेव अस्ति, यत् यैः पुण्यैः एतादृशानां भवताम् अस्माकं परिचयः जातः, अनन्तरम् एतादृश भगवत्कथानाम् अस्माकं स्मरणं भवति, अतः एतादृशानां महोदयानां धन्यवादम् अहं यद्यपि कर्तुं सामर्थ्यं नास्ति, तथापि कतिचन तुच्छवाक्यैः महोदयस्य धन्यवादम् अत्र अहं कर्तुम् इच्छामि। वाक्कुसुमैः धन्यतावादं कृत्वा अत्रैव अन्ये च ये श्रवण संस्कारं प्राप्तुम् अत्र आगतवन्तः श्रोतृगणाः, तेषां सर्वेषामपि अत्यन्तं हृदयेन धन्यवादं करोमि। यतोहि श्रोतारः यदि न भवन्ति तर्हि वक्ता एकः किमपि कर्तुं न शक्नोति, तस्मात् श्रोतॄणाम् अत्यधिक प्रमुखता सर्वत्रापि उच्यते एव। अतः श्रोतृगणः अपि अत्र श्रद्धया आगत्य उपविश्य श्रुतवन्तः सर्वेपि, तस्मात् सर्वेषामपि धन्यवादाः। केसी शिक्षा द्वारा
एषः कार्यक्रमः चालितः। अत्र प्रत्यक्षरूपेण परोक्षरूपेण च ये सहायं कृतवन्तः तेषां सर्वेषामपि हृदयेन हार्दं धन्यवादम् अहं करोमि। एतस्य कार्यक्रमस्य व्याख्यानमालायाः द्वितीयं कुसुमम् अद्य निर्विघ्नतया सम्पूर्णम् अभवत्, विकसितम् अस्ति इदं कुसुमम्। अतः एतस्य कुसुमस्य अपि वयं रसास्वादं कुर्मः, गन्धास्वादं च कुर्मः। श्वः पुनः एतस्मिन् एव समये अस्मिन् अत्र कार्यक्रमः भविष्यति। नूतनः महोदयः नूतनेन विषयेण सह अत्र आगमिष्यति। सर्वेषामपि कृते अहं तु अत्र प्रार्थयामि, श्वः अपि अवश्यम् आगच्छन्तु, स्वबान्धवैः सह आगच्छन्तु। संस्कृतसप्ताहनिमित्तं सर्वान् अपि वयमपि प्रचोदयामः। आगत्य संस्कृतम् अस्तु, सम्भाषणं न पठन्ति चिन्ता नास्ति, न्यूनातिन्यूनं श्रवणं वा कुर्वन्तु। श्रवणेन अपि बहूनि पापानि नश्यन्ति। तस्मात् अवश्यं वयं सर्वेपि अत्र पुनः पुनः आगत्य अस्माकं श्रवणसंस्कारं वर्धामहे इत्येव उक्त्वा अधिकं समयं च न स्वीकृत्य अत्रैव उपसंहरामि मामकीनं गिरं। वन्दना माताजी, भवतीमेव पुनः अहम् अत्र प्रार्थयामि शान्तिपाठेन सह अस्याः सभायाः उपसंहारं क्रियताम्। ॐ सहना भवतु, सहनो भुनक्तु, सह वीर्यं करवावहै, तेजस्वी नावधीतमस्तु मा विद्विषा वही। ॐ शान्तिः शान्तिः शान्तिः। सर्वेषामपि धन्यवादः। महोदय, भवतां पुनः पुनः वयम् इतोपि अग्रे श्रोतुकामाः स्मः। अवश्यं भवतां दर्शनं पुनः पुनः अत्र अस्माकं सभायां यच्छन्तु इति भवतां कृते अहं प्रार्थयामि। धन्यवादः सर्वेषाम्। हरे कृष्ण। तोंद्रे इल्ल कथम् आसीत्? सुन्दरम्। अद्य प्रवचनात् तु बहु सुन्दरम्। सत्यं सत्यं सत्यं। ह्यः किञ्चित् विलम्बः अभवत् किल, परन्तु अद्य सूक्तसमयेन प्रारम्भितवान्। बहु विषयस्य निरूपणं कृतवान्। निरूपणम् अपि सुन्दररीत्या निरूपणं कृतवान्। पुनः पुनः यदि शृण्मः सम्यक् सम्भाषणं, संस्कृतं, शास्त्रे कथम् आसीत् संस्कृतम्? आमाम्, अवश्यं। यदि एतत् भागवत एव भागवतसप्ताहः अपि भवति चेत् बहु विषय संस्कृतेन भागवतं संस्कृतेन ज्ञातुं शक्यते। आवश्यकं संस्कृत कन्नड मातृभाषाम् अस्ति किल, परन्तु संस्कृतेन कथं भवति, संस्कृतस्य माधुर्यम् एव विभिन्ना आसीत्। अस्ति, महोदयाः सन्ति,
संस्कृते भवतु वक्तुं सन्ति। आमां सन्ति, परन्तु श्रोतॄणां बहु विरलाः सन्ति। एतत् पश्यतु, समस्या। केवलं 10 वा 5 आम्, किं? न जानामि। सर्वत्र अहं पुनः प्रेषयिष्यामि, अद्य पुनः प्रेषयामि स्म, मध्याह्ने पुनः प्रेषयामि। तर्हि श्वः न कति जानामि, जनाः भवन्ति, कति श्रोतॄणां भवन्ति? इदानीं सर्वेषां कृते दूरवाण्या सम्पर्कं कृत्वा आगच्छन्तु आगच्छन्तु इति वक्तव्यं वा, अहं न जाने। करोतु, एकवारं सन्देशः प्रेषयतु। प्रेषयामि, अहं प्रेषयामि स्म, परन्तु न आगच्छेत्, न आगच्छेत्, किमपि न। अस्तु, पश्यामः। ते चिन्तयन्ति रेकॉर्डिंग न ऑफ कृतवान्, एकनिमिषः।